विश्वोपप्लवशमनैकबद्धदीक्षं विश्वासस्तवकितचेतसां जनानां। पश्यामः प्रतिनवकान्तिकन्दलाद्रं पश्यामः फदि फदि शैशवं मुरारेः। मौलिश्चन्द्रकभूषणामरकता स्तम्भाभिरामं वपुः वक्त्रं चित्रविमुग्धहासमधुरं बाले विलोले दृशौ। वाचः मदगजा श्लाघ्या विलासस्थितिः अन्दं मन्दमयेक एष मधुरा वीधिमितो गाहते। पादौ पादविनिर्जिताम्बुजवनौ पद्मालयालङ्कृतौ पाणिवेणुविनोदनप्रणयिनौ पर्यन्तशिल्पश्रियौ। बाहुदोहदभाजनं मृगदृशां माधुर्यधारा गिरो वक्त्रं वाग्विभवातिलङ्घितमहो बालं किमेतन्महः। बर्हनाम विभूषणं बहुमतं वेषाय शैशेरलं वक्त्रं दित्रिविशेषकान्तिलहरी विन्यासधन्याधरं। शीलैरल्पधियामगम्य विभवैः शृङ्गारभङ्गिमयं चित्रं चित्रमहो विचित्रतमहो चित्रं विचित्रं महः। अग्रे समग्रयति कामपि केळिलक्ष्मीम् अन्यासु दिक्ष्वापि विलोचनमेव साक्षी। हा हन्त हन्त पथधूरमहो किमेतत् आसीत् किशोरमयमम्भ जगत्त्रयं मे।